अस्तु मान्यः मङ्गलाचरणं कुर्मः। यस्य यस्य ज्ञानदया सिन्धोरगाधस्यानघागुणाः सेव्यतामक्षयो धीराः स श्रिये चामृताय च। नमः सर्वेभ्यः भवद्भ्यः श्रोतृभ्यः। अस्माभिः गते पाठे यद्यत् पठितं तद् एकवारं वयं पठामः मान्यः, स्मरामः। वयं तावत् अमरकोशः इत्याख्यं ग्रन्थं पठन्तः स्मः। अस्य ग्रन्थस्य तत्र आ, 50तमः पाठः गतपाठः अस्माकं क्रमे प्रवृत्तः मान्यः। अत्र वयं ब्रह्मपुत्रस्य द्वे नामनि सनत्कुमारो वैधात्रः इति, किञ्च अश्विनोः षड् नामानि स्वर स्वरवैद्यावश्विनी सुतौ नासत्यावश्विनौ दस्रावाश्विनेयौ च तावुभौ इति पठितवन्तः। ततः इदानीम् एकपञ्चाशः पाठः अस्माकं क्रमे आरब्धः भवति। तत्र द्विपञ्चाशे पद्ये पूर्वस्यादेः एकं नाम पद्यार्धेन पठिष्यामः, देवगायकानाम् एकं नाम पद्यस्य उत्तरार्धेन पठिष्यामः। स्त्रियां बहुष्वपसरसः स्वर्वेश्या उर्वशीमुखाः हा हा हुश्चैव माद्या गन्धर्वास्त्रिदिवौकसाम् इति। आ, पश्यामः। अत्र व्याख्याता किं वक्तुकामः इति। एकक्षणम्। हा, हा, लेखनीं स्वीकृत्य स्त्रियां बहुषु अपसरसः। अप्सरस शब्दः अस्ति मान्यः, मूलतः सकारान्तः। एषः स्त्रीलिङ्गे भवति, किञ्च नित्यबहुवचनान्तः एषः शब्दः भवति। स्त्रियां बहुषु अपसरसः। स्वर्वेश्याः उर्वशी मुखाः। नाम स्वरशब्दः अस्माभिः स्वर्गार्थे पूर्वं पठितः एव। तर्हि तत्र अ, स्वर्गस्य वेश्या भवति एषा, या अप्सरा इति उच्यते। उर्वशी मुखाः नाम ऊर्वशी, उर्वशी तेषु उर्वशी मुखं, येषां मुखं नाम मुख्या अथवा प्रथमा, अथवा तासु मुख्यपदे तिष्ठति या सा।
वेषम् अर्हति अथवा वेषेण दीव्यति अथवा आचरति। वेषेण पण्ययोगेन वा जीवति या सा वेश्या भवति इति वेश्यानामसु अग्रे कदाचित् इतोपि चर्चा भवेत्। तर्हि ऊर्वशी मुखाः याः सन्ति स्वर्गे स्वर्वेश्याः तासां कृते अप्सराः इति उच्यते। ऊर्वशी मेनका रम्भा इत्यादयः याः सन्ति तासां कृते अप्सरस् शब्दः अस्ति एषः नित्यबहुवचनान्तःशब्दः इति लिङ्गानुशासने अपि क्वचिदस्ति अपसराः अपसरसः अपसरसः अपसरोभिः अपसरोभ्यः अपसरोभ्यः अपसरसाम् अप्सरसाम् अप्सरस्सु अप्सरसुः एवं नित्यबहुवचनान्ततया रूपाणि अवगन्तव्यानि। अद्भ्यः सरन्ति इति विग्रहः क्रियते। अप् इति पकारान्तः शब्दः जलार्थे भवति। अप् इति उपपदे सृधातोः सरते रसुन् असुन् प्रत्ययः भवति तस्य असुन् अस् इति अवशिष्यते। अप् सृ अस् गुणः भवति। सृ एतस्य ऋकारस्य स्थाने अर्गुणः भवति उर्णरपरः इति रपरसन् च सः भवति। अतः अप सर अस् अप अप्सरस् एवं शब्दः सिद्धः भवति। बहुवचने जसि प्रत्यये अप्सरस् अस् अप्सरसस् सस्य ऋतुविसर्गे सति अप्सरसः इति रूपं तत्र सिद्धं भवति नाम। अतः यावत्यः अपि उर्वश्यादयः उर्वशीमुखाः सन्ति तासाम् एतत् एकं नाम भवति इति भावः। समीचीनं स्पष्टः एषः विषयः मान्यः। महोदय हाँ इत्युक्ते हाँ स्वर्वेश्य अपरा नाम अस्ति अप्सरसः। नास्ति नास्ति स्वर्वेश्या उर्वशीमुखाः नाम अप्सरस शब्दस्य अर्थकथनम् एतत् कृतमस्ति। मतलब कि अस्तु अप्सरा क्या होती है? स्वर्ग की वेश्या वो कौन है? उर्वशी इत्यादयः ताः सन्ति इति भाव। हाँ, सिद्धा संज्ञा नास्ति स्वर्वेश्या इति, परन्तु अर्थं बोधयितुम् एवं शब्दप्रयोगः कृतः इति भाव। सम्यक्। अस्तु महोदय। अप्सरा इति कदा उपयुज्यते महोदय? अ, मया प्रश्नः न गृहीतः भवत्याः न महोदय। अत्र अधः अप्सरा इति अपि अस्ति खलु। अप्सरसः तु अतः प्रायः उत्तमं। बहुवचने अस्ति। तदेव बहुषु इति प्रायो वादः। नाम बहुवचने एषः शब्दः अस्ति इति प्रायशः कथ्यते, सर्वात्मना तथा नास्ति। एकवचनं द्विवचनमपि अस्ति तत्र। कुतः इति चेत् अनचि च इति सूत्रे अप्सराः इति भाष्यप्रयोगात् महाभाष्ये एकवचने अपि प्रयोगः कृतः अस्ति। अप्सराः अप्सरसौ अपसरसः एवं तर्हि रूपाणि भविष्यन्ति। अतः अस्तु बहुवचने एव एषः शब्दः इति तु प्रायशः उच्यते। वस्तुतः सर्वात्मना तथा नास्ति, एकवचने अपि प्रयोगाः दृश्यन्ते इति भावः। तत्रापि स्त्रीलिङ्गे एव खलु। स्त्रीलिङ्गे एषः शब्दः नित्यस्त्रीलिङ्गे अस्तु महोदय। एव। अतएव शब्दार्णवे अपि पश्यन्तु, स्त्रियां बहुषु अप्सरसः स्यात्। नाम बहुषु बहुवचने अप्सरसः इति स्त्रीलिङ्गे, एकत्वे अप्सरा अप्सराः अपि एकत्वविवक्षायाम् अप्सराः इत्यपि प्रयुज्यते इति अस्ति। एवमस्ति। परन्तु एषः कथयति एकम् उर्वश्यादेः। नाम उर्वश्यादेः एकं नाम अस्ति। किं तत्? अप्सराः। वस्तुतः एषः स्वर्वेश्य इत्यस्यापि व्याख्यानं करोति अत्र पश्यन्तु।
स्वः अर्थात स्वर्गस्य वेश्याः। उर्वशी शब्दस्यापि व्युत्पत्तिं कथयति पश्यतु। उरून् महतः अश्नुते व्याप्नोति वशीकरोति इति यावत् कर्मण्यण् संज्ञापूर्वकस्य विधेरनित्यत्वात् वृद्धिः न वृद्धिः मूलविधातु कः एवं रीत्या उर्वशी शब्दस्य विषये अपि एषः उक्तवान्। यद्यपि ग्रन्थकारस्य अत्र पश्यन्तु एकम् उर्वश्यादे नाम उर्वश्यादेः एकं प्रसिद्धं नाम अस्ति किं तत् अप्सरा अप्सरस् शब्दः तस्य अप्सराः अप्सरसः अप्सरसः एवं रूपाणि भवन्ति इति भावः। अत्र स्पष्टता चेत् अग्रे गच्छामः। महोदय अत्र अस्य वाक्यस्य को अर्थः महोदय संज्ञा अत्र एकं तु महोदय उपरि अस्ति न महोदय स्त्रियां बहुषु अप्सरा स्यात् एका अप्सरा अपि इति शब्द आर्णवाच् इत्युक्ते शब्दार्णवाच् नाम शब्दार्णवकोशः कश्चन अस्ति तत्र एवं अस्तु उक्तम् अस्ति। अस्तु अग्रे अपि महोदय कुछ कुछ लिखितम् अस्य शुभया शब्द शुभं या शब्दवद्रूपम् इति मुकुटेन उक्तं तत् चिन्त्यं नाम तत् सम्यक् नास्ति। शुभं या शब्दवत् रूपाणि भवन्ति इति नास्ति। अप्सर शब्द से शांतत्वात् कि भैया ये शुभम या की तरह आकारांत नहीं है, ये तो सकारांत है। इसलिए मुकुट ने कुछ भी कुछ जो कहा है वो गड़बड़ है, तत्सम्यक नास्ति तथा न वक्तव्यम् इति भाव। अस्तु अग्रे अपि महोदय एकं पङ्क्ति अस्ति न महोदय संज्ञापूर्वकस्य विधे हाँ अत्र नित्यत्वात् पश्यतु नावृत् आम् उरु महोदय उरु इति उपपदे सति वश धातोः नैव उर्वशी उरु अश धातु उरु प्लस अश यण संधि भवति। रु इत्यत्र यः उकारः तस्य व भवति। उर्वश कर्मण्यण इत्यनेन अण भवति। उर्वश उर्वश टिड्ढण इत्यनेन ङि भवति उर्वशी। तर्हि अणि परतः अश् इत्यत्र अकारस्य अथ उपधायाः इत्यनेन वृद्धिः स्यात्। तथा चेत् उरु आश इ उरुवाशी इति स्यात् नाम वृद्धिः स्यात् अथ उपधायाः इत्यनेन। सा वृद्धिः न भवति। तत्र एका परिभाषा भवति संज्ञापूर्वकस्य विधिरनित्यः नाम संज्ञाशब्दः यदि अस्ति तत्र कश्चन किमपि कश्चन विधिः यदि प्राप्यमाणः भवति सः अनित्यः भवति नाम लक्ष्यानुरोधेन प्रवर्तते न प्रवर्तते अपि। उर्वशी इति काचित् संज्ञा अस्ति, अतः अस्यां संज्ञायां तत्र उपधा वृद्धिः न भवति इति भावः इत्यस्ति विषयः। परिभाषा अस्ति एषा एका संज्ञापूर्वकस्य विधिरनित्यः संज्ञापूर्वको विधिरनित्यः इति। अतः अतोपधायाः इत्यनेन प्राप्यमाणः सरलतया अवगन्तव्यं चेत् अत उपधायाः इत्यनेन उरु अश् इति स्थिते अश् इत्यत्र अत उपधायाः इत्यनेन अकारस्य प्राप्यमाणा वृद्धिः संज्ञापूर्वको विधिरनित्यः इत्यनया परिभाषया न भवति। निमित्तानि सन्ति चेदपि न भवति इति भावः। अतः संज्ञापूर्वकः विधिः अत्र कः अस्ति अतोपधाय इत्यनेन वृद्धिः या क्रियमाणा अस्ति सा। अस्तु सम्यक् इत्युक्ते महोदय इत्युक्ते इयं परिभाषा महोदय अत उपधाया इति सूत्रेण न न न सूत्रस्य कृते एषा परिभाषा बहुत्र प्रवर्तते अत्रैव न बहुत्र यत्र यत्र संज्ञापूर्वकः विधिः भवति तत्र सर्वत्र प्रवर्तते। एवम् अस्ति। सा च परिभाषा क्रमेण कौमुद्यादिषु अथवा काशिकादिषु पठ्यते मन्ये। अत्र सद्यः एतावदेव जानातु यत् वृद्धिः या प्राप्ता तस्याः वारणाय एषा परिभाषा उच्यते इति। सम्यक्। को अर्थः महोदय उरु अश्नाति इति? उरून् महतः अश्नुते व्याप्नोति वशी अश्नुते इत्युक्ते खादति इति वा? न न तस्य अर्थः अत्र उक्तः व्याप्नोति व्याप्नोति
उरून् व्याप्नोति। उरु, उरुः। हाँ, उरु, उ उरु शब्दः। उरु उरु शब्दः। इति दीर्घ उकारान्तः अस्ति खलु? उरून्, हाँ तदस्ति, परन्तु एकः शब्दः अस्ति ऊरु, एकः शब्दः अस्ति उरु। उरुः शब्दः यः अस्ति सः स्थूलार्थे अपि भवति, महतः अर्थे अपि भवति, महान् इति अर्थे, अतएव उक्तवान् उरून् महतः। हम्म, तर्हि महान्तः ये केऽपि व्याप्नोति, नाम ये महान्तः अपि सन्ति, बहवः योगिनः तपस्विनः, आत्मानं निग्रहाचारिणः मन्यन्ते, तानपि वशीकरोति या। उरु शब्दः महान्, महतो अर्थे, नाम स्वकीयेन रूपेण सौन्दर्येण अ, वशीकरोति। वशीकरोति या, सा उर्वशी इति अस्ति। एषः भावः अस्ति। अत्र वार्तिकमपि किमपि दत्तमस्ति खलु? मूलविभुजादित्वात् को वा। तत्तु भिन्नः प्रकारः उक्तः, नाम हम्म, कर्मण्येन अपि भवितुमर्हति, हम्म, विभुजादिभ्यः इति एकं वार्तिकम् अस्ति, तेन कप् प्रत्ययः अपि भवितुमर्हति। कप् प्रत्ययः चेत् तर्हि उपधः वृद्धेः प्रसङ्गः नास्ति, तथा चेत् संज्ञापूर्वकविधिर्नित्य इत्यपि नापेक्षितम्। कप् प्रत्ययस्य अस्तु। अवशिष्यते, उर्वशी इति भविष्यति, ततः स्त्रियां ङीप् वा ङीष् वा कश्चन करणीयः, तावदेव। तदेव मुखशब्देन आद्यर्थेन, नाम मुखशब्दः प्रथमार्थे स्वीकृतः वर्तते अत्र, आद्यर्थेन रम्भा मेनका घृताचि तिलोत्तमादीनां ग्रहणम् इति भावः। स्पष्टं वा महोदय? आं महोदय। स्पष्टं महोदय, धन्यवादः। अग्रे देवगायकानाम् एकम् इति कथयति। देवगायकानाम् एकम्। हा हा हू हुश्चैव माद्या गन्धर्वास्त्रिदिवौकसाम्। गन्धर्वाः नाम देवगायकाः, ये तत्र गायनं कुर्वन्ति। हा हा इति। हा हा शब्दः अव्युत्पन्न प्रातिपदिक, नाम से व्युत्पत्तिः न चिन्त्यते इति एकः पक्षः। अतः परम्परया लब्धः एषः शब्दः यथा लब्धः तथैव स्वीक्रियते। हम्म? सम्यक्। अतः विश्वपाशब्दवत् रूपाणि भवन्ति, क्वचित् भिद्यन्ते। हा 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 हौ हा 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 एवं रूपाणि भवन्ति। शब्दानां पक्षद्वयमस्ति खलु, अव्युत्पत्तिपक्षः, व्युत्पत्तिपक्षः। आं प्रातिपदिकम् अपि च। अतः एतत् पारम्परिकः शब्दः यथा लब्धः तथैव स्वीक्रियते, एतेन व्युत्पत्तिपक्षः अपि विचारितः। हा इति शोकव्यञ्जकशब्दं जहाति। हा हा। हा इति शब्दः शोकार्थे प्रयुज्यते खलु। हा धिक्, हा देव, किं जातम्। अतः हा जहाति नाम हा इति शोकशब्दं त्यजति, त्याजयति वा। अतः हा इति अव्ययभूते उपपदे ओहाक् त्यागे इति धातोः विच् प्रत्ययः। हम्म? तर्हि हा, ओहाक् एतस्य हा अवशिष्यते, ओ एतस्य उपदेशजननासिक इत्यनेन इति संज्ञा, क एतस्य हलन्त्यम् इत्यनेन इति संज्ञा, हा इत्येव अवशिष्यते। तर्हि हा हा विच तु सर्वलोपं प्राप्नोति, हा हा इति जायते। तथा चेत् बहुवचने, द्वितीय बहुवचने भेदः भवति। अव्युत्पत्तिपक्षे तु हा हा शब्दस्य हाहान् इति रूपं भविष्यति, कुतः, आतो धातोः एतत् तत्र प्रवर्तते, अतः हाहान् भवति। व्युत्पत्तिपक्षे तु आतो धातोः
हाँ, आतो आतो धातो इति अव्युत्पत्तिपक्षे न प्रवर्तते, अप्राप्ते न प्रवर्तते, अतः प्रथमः पुरुषवर्णः तस्मात् छसो नः पुंस् इति हा हा निति भवति। यद् यदा तु व्युत्पत्तिपक्षः स्वीकृतः तदा हा इति धातुः अस्ति अधुना अत्र, अतः तदातु हा हान् इत्येव तत्र नैव द्वितीयबहुवचने यथा विश्वपः इति भवति तद्वत् हा हः इति रूपं भवति इति अस्ति विशेषः मान्यः। स्पष्टम्? महोदय गन्धर्वाः तु देवयोनयः खलु आम् आम् पूर्वं पठितवन्तः। आम्, नाम देवयोनिषु अपि गायकविशेषाः ते। अप्सरसः अपि तत् देवयोनयः हा, इति यतः गण्यते वा? स्वर्गेण सम्बन्धः अस्ति अतः कारणात् तत्रैव वसन्ति खलु। इति इति अवधारणा तथा अस्ति। महोदय अत्र द्वित्वं केन सूत्रेण जातम्? कुत्र? अत्र महोदय हा हा इति व्युत्पत्तिपक्षे हम्म। हा इति जो अत्यधिगण धातु महोदय अत्र श्लूक् आदौ करणीयं महोदय। श्लू तु न भवति खलु, तदर्थं कर्तृर्थकः सार्वधातुकः परतः अपेक्षितः। विच् तु अ, सार्वधातुकः नास्ति, अतः शप् एव नागच्छति, तर्हि श्लुः अपि कुतः? हा, अतः अत- हा अत- अत- उपपदे सति हा धातौ विच् प्रत्ययः तस्य सर्वलोपः तावदेव। किन्तु महोदय अत्र हा हा इति कथं श्रूयते महोदय? कुत्र? द्विवारं द्वि अत्र महोदय हा हा, हा इति। तदेव उक्तं खलु, अत्र पश्यतु, हा इति एकम् अव्ययम् अस्ति, शोकव्यञ्जकम्। अस्तु जैसे कि एकम् उदाहरणं दीयते खलु कौमुद्यां, हा कृष्णा भक्तम्, यत् कृष्णस्य भक्तः यः नास्ति तस्य कृते हा अर्थात् शोकम् अस्ति, यः कृष्णस्य भक्तः नास्ति, हाहाकारः नाम सर्वत्र शोकः एव जातः इति अव्ययम् अस्ति। तद् अव्ययं भवति उपपदम्। तस्मिन् उपपदे ओहाक् धातोः विच्, ओहाक् एतस्यापि हा अवशिष्यते, हा हा विच्, विचः सर्वलोपः, हा हा इति जायते। अस्तु इत्युक्ते अत्र महोदय उपपदम् उत्पत्समासः कृतः। आम् आम्, उपपदसमासः अस्ति महोदय। अस्तु अस्तु सम्यक्, उत्तमम्। एवमेव हुः अस्यापि पक्षद्वयमस्ति, अव्युत्पत्तिपक्षः एकः, यत्र व्युत्पत्तिः न भवति परम्परयामेव स्वीक्रियते, व्युत्पत्तिपक्षम् अपि विचारयति। हू इति ह्वयति, हेयः क्विप्। हम्म, एकक्षणं पश्यामः। हू इति ह्वयति, अस्तु, ह्वेयः, अच्छा विग्रह हू एतस्य विग्रहः कृतः, हू इति ह्वयति नाम हू एवं रूपेण आह्वानं करोति यः सः। तथा वयम् आह्वानं कुर्मः तर्हि कथं कुर्मः? अरे, हे, भोः एवं शब्दान् प्रयुञ्ज्महे खलु। सः ह्वयति अर्थात् आह्वयति, ह्वय आह्वानार्थकः धातुः, तदर्थं सः किं प्रयुङ्क्ते? हू। अतः हू हू एतस्य विग्रहः एवम् उक्तः, कः? हू इति ह्वयति नाम हू एवं शब्दं प्रयुज्य यः आह्वानं करोति सः हुहुः। हू एवं उपपदे ह्वे धातु ञकारस्य इति संज्ञा भवति, ह्वे धातोः क्विप् प्रत्ययः भवति, क्विप् च का स्थितिः जाता? हू हू क्विप्, क्विपः सर्वलोपः, क्षन्तव्यं, हू ह्वे क्विपः सर्वलोपः, वचो बीजादिनाङ् इत्यनेन सम्प्रसारणं भवति। ह्वे इत्यत्र वकारस्य उकार सम्प्रसारणं, का स्थितिः जाता? हू ह उ ए, सम्प्रसारणाच्च इत्यनेन पूर्वरूपं भवति। हू हू हू, हलः इत्यनेन दीर्घः भवति, नाम द्वितीयस्य ह्रस्व उकारस्यापि ऊकारः एव भवति। हू
हु सम्यक् हु एवं रूपं सिद्धमत्र भवति। सम्यक्। गन्धर्वस्य नाम विशिष्टः वा महोदय? आमामाम् एतदपि तदेव हु चैव माद्याः हा हा हुश्च एव आद्याः गन्धर्वः नाम गन्धर्वापि बहवः स्युः एते तेषु आद्याः सन्ति नाम मुख्याः प्रथमाः च सन्ति। एते दिवौकसां गन्धर्वाः सन्ति। दिवौकसः के देवाः। देवपर्याय देव नाम पर्याये देवपर्याय शब्देषु दिवौकस शब्दः पठितः खलु अस्माभिः। तो दिवौकसां नाम देवानाम् एते आद्याः क्षन्तव्यं त्रिदिवौकसः त्रिदिवौकसानां त्रिदिवौकसाम् अर्थात् देवानाम् एते आद्याः गन्धर्वाः सन्ति के हा हा हु इति एतेन पदेन ये उच्यन्ते व्यवह्रियन्ते ते। समीचीनम्। अन्य तत्र बहुविधम् अस्ति तद्भवन्तः पश्यन्तु। मुख्यं तु अत्र ते उक्तं मया। अग्रे मध्ये खण्डनमण्डनादिविचाराः सन्ति। अतः महोदय अत्र वाक्य कि किमस्ति महोदय, यथा कुम्भं करोति इति कुम्भकार, अत्र किमस्ति महोदय? हा कुत्र हा कृते यथा कुम्भं करोति इति कुम्भकार विग्रहवाक्यं महोदय, अत्र हा हा इति शब्दस्य कृते विग्रहवाक्यं किमस्ति महोदय? हा जहाति। अत्र पश्यतु हा इति शोकव्यञ्जकं शब्दं जहाति नाम त्यजति नाम हा तत् हा अत्र अन्तर्भावित्रेण अर्थः अपि स्वीकर्तुं शक्यते। नाम कदापि शोकः नास्ति तस्य सविधे अत एव गायकः खलु सर्वदापि शोकात् निवृत्तिं करोति। यथा म्यूजिक् शृणुमः यदा सङ्गीतं शृणुमः चित्तशान्तिः लभ्यते। अतः शोकनाम्नः तस्य सविधे विषय एव नास्ति। हा जहाति अथवा त्याजयति। एवं विग्रहे हा हा शब्दः साधनं। हुः इति इत्यस्य कृते अपि समानरीत्या महोदय हु इति हु। आह्वयति तत्र तु एवं विग्रहः हु इति ह्वयति नाम हु एवम् उक्त्वा यः आह्वानं करोति सः हुहुः भवति इति भावः। उपपदसमासः एव उभयत्र। यथा अत्र कृत् प्रत्ययः क्विप् क्रियते तत्र अस्माभिः कः विच् कृतः खलु पूर्वम् अत्र विच् कृतः हा हा व्युत्पत्तिपक्षे। विच् इति महोदय प्रायः छान्दसः गृह् प्रत्ययः महोदय। न न लोके अपि भवति लोके। लोके अग्रे महोदय एका पंक्ति अस्ति महोदय, गन्धर्वो वीति हाहासोः इति संसार आवर्तात्। अस्य पंक्तेः को अर्थः? गन्धर्वो नाम एषः सकारान्तः शब्दः अपि अस्ति इति केचन वदन्ति। गन्धर्वो वीति हाहसोः गन्धर्वशब्दः वीत्यर्थे हा हा इत्यर्थे तर्हि हा हा हस् शब्दः कैश्चित् स्वीक्रियते। यथा अप्सरस् एतस्य अप्सराः इति जातं खलु तद् हा हस् इति शब्दस्य हा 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 इत्यपि भवति। अतः केचन क्वचित् एषः सकारान्तः अपि पठ्यते इति संसारावर्तकोशे कुत्रचित् उक्तम् अस्ति अथवा संसारावर्ताख्ये ग्रन्थे कुत्रचित् उक्तम् अस्ति। रत्नकोशे अपि सकारान्ततया प्रयोगः दृश्यते गन्धर्वो हाहसि प्रयुक्तः। तर्हि हाहस्य शब्द यथा मनस् शब्दस्य सप्तमी एकवचनं मनसि हाहसि एवमपि भवति। भोजस्तु हहाहुः शब्दयोः अव्ययत्वमाह अस्तु भिन्नः अपि विचाराः सन्ति। अवगतम्? आं महोदय। तर्हि सम्यक् अहं चिन्तयामि अद्य पर्याप्तं भवतां न, धन्यवादः। अग्रे महोदय गन्धर्व इत्यस्य कृते अपि अ, काचित् व्युत्पत्तिः दत्ता महोदय।
एकक्षणं पश्यामि। अग्रे महोदय। अग्रे अग्रे उपरि, हा अस्तु। उपरि उपरि, हा आं महोदय, आं महोदय। सत्यम्। एकक्षणं गन्धं, हा एतदपि पश्य। गन्धम् अर्थात् सौरभं नाम सुगन्धम्। अर्वति, अर्वगतौ, गन्धं प्रति गच्छति अथवा गन्धयुक्तः यः भवति तर्हि एवं विग्रहे कर्मण्यण् इत्यनेन अण् प्रत्ययः गन्ध अर्व अण्। शकन्ध्वादिषु पररूपं वाच्यम् इत्यनेन गन्ध अर्व अनयोः पररूपं भवति, अन्यथा गन्धार्व इति भवति स्म, परन्तु शकन्ध्वादिगणे अस्यापि अन्तर्भावः करणीयः। आकृतिगणः सः मन्तव्यः, अतः गन्धर्वः इति प्रयोगः साधनीयः। सम्यक् महोदय। हाँ, अर्व गतो इति महोदय प्राय अर्थ अहं मन्ये महोदय हिंसायाम् इति अपि दत्तं महोदय। न हिंसार्थम् अत्र किमर्थं स्वीकुर्मः? यदि गन्धर्वः हिंसकः भवति तर्हि तु भिन्नः विषयः। हाँ, तर्हि अत्र तादृशं महोदय कोष्टके दत्तं न महोदय भवादिगणे परस्मैपदसहित वर्गीयान्त हा इति। पवर्गीय पवर्गीयान्त नाम प फ ब भ बकारान्तः स्यात् विषयः ब अर्ब। अस्तु। परन्तु गन्धर्वः इति तु न श्रूयते, गन्धर्वः इति श्रूयते खलु। तर्हि कथं पवर्गीयान्तः? अहं मन्ये महोदय अर्व इति हिंसायाम् इति अर्थे दत्तं महोदय न न, तत्र धातुः। एकः उपायः इतोपि अस्ति। पवर्गीयान्तः यदि धातुः स्वीकरणीयः एषः तर्हि एकः न्यायः अस्ति, भवयोरभेदः। सः पाणिनेः प्राक्तने व्याकरणे कुत्रचित् सङ्कीर्तितः अस्ति सः न्यायः। अतः तेन न्यायेन अत्र बकारवकारयोः अभेदः उच्यते इति कारणतः वकारः अत्र युज्यते, अस्ति तथा अस्ति। सा चर्चा कदाचित् अस्माकं पूर्वं प्रवृत्ता आसीत् भवयोरभेदविषये इति चिन्तयामि, मया समूहे अपि प्रेषितमासीत् मध्ये। आं महोदय। मम शब्दावधानम् इति पुस्तके सः विचारः अपि अस्ति। अतः तथापि यतः हिंसार्थः अत्र न युज्येत, अतः ग्रन्थकारेण तद् लेखनीयं न लिखितवान्, परन्तु अत्र मया एवं चिन्त्यते एवं भवितुमर्हति इति। अस्तु महोदय, अग्रे अपि महोदय एकपङ्क्तिः अस्ति महोदय गन्धर्व तु नभश्चरे पुंस्कोकिले गायने च मृग्भेदे तुरंगम्ये। नभश्चरः यः अस्ति, यः नभसि चरणं करोति, तस्मिन् अर्थे अपि गन्धर्वशब्दः अस्ति। पुंसकोकिलः, कोकिलः, गायनः, कश्चन मृगः, तुरङ्गमः अर्थात् अश्वः, अन्तराभवदेहे च, अन्तराभवदेहे च, एषु एषु अर्थेषु गन्धर्वशब्दः प्रयुज्यते इति अस्य अर्थः। प्रक्षिप्तश्लोकः एषः। अस्तु, अन्ते अन्ते अपि महोदय एकपङ्क्तिः अस्ति न आद्येन अत्र तुम्बुरु। पश्यतु, अत्र पश्यतु। हुहुश्चैवम् आद्याः, तर्हि आद्यशब्देन के ग्राह्याः? हुहुश्च एवम् आद्या, एवम् आद्याः सन् न हा हा हुहुश्च आदौ आदौ तद् आद्याः इति प्रथमाविभक्ते बहुवचनान्तम् अस्ति आद्यशब्दस्य। तर्हि आद्यशब्देन किं ग्राह्यम् इति चेत् आद्येन तुम्बुरु कश्चन गन्धर्वः अस्ति, विश्वावसु अपि कश्चन अस्ति, चित्ररथः इत्यादीनां सङ्ग्रहः तत्र भवति इति भावः। अस्तु, इत्युक्ते महोदय यथा उर्वशी इति मुखा तत्रापि महोदय अन्ये यः अप्सरसा सन्ति तस्य ग्रहणम् अत्रापि समानरीत्या न महोदय। सत्यं सत्यं तथैव तत्। तथैव। सम्यक्। तर्हि हाँ, सम्यक् महोदय। वयम् अग्रिमे पाठे तत्र बहूनि सन्ति इमानि, पञ्चज्वालायाः न न, तथा न, 34 अग्नेः नामानि पठिष्यामः वयं। न 34
अग्निनाम्नाम् आरम्भम् अग्रिमे पाठे करिष्यामि। तत्र अद्य प्रातःकाले यद्यपि कक्षा स्वीकरणीया आसीत्, परन्तु मम किञ्चित् अनारोग्यवशात् अहं प्रातः, यद्यपि ह्यः एव अनारोग्यम् आरब्धमासीत्, अतः ह्यः रात्रौ सन्देशं न प्रेषितवान्, तत् प्रातः न शक्तवान्। तथापि भवन्तौ कक्षार्थम् आगतौ, नितान्तं धन्यवादान् अर्पयामि। भवतोः कृते मङ्गलाचरणं कुर्मः। ॐ विश्वानि देव सवितर्दुरितानि परासु वा, यद्भद्रं तन्न आसु वा। यस्य ज्ञानदया सिन्धोरगाधस्यानघागुणाः, सेव्यतामक्षयो धीराः सश्रिये चामृताय च। एवञ्च अमरकोशः इत्याख्यस्य ग्रन्थस्य एषः अस्माकं क्रमे 51तमः पाठः सम्पन्नतां गतः। अग्रिमकक्षायाम् अग्रे पुनः मिलामः। तावता नमः सर्वेभ्यः, भवद्भ्यः श्रोतृभ्यः नमः। नमो नमः। शुभरात्रिः।